प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरन् नित्यमायुः कामार्थसिद्ध्यै प्रथमं वक्रतुण्डं च एकदन्तं तृतीयकं तृतीयं कृष्णापिङ्गाक्षं गजवक्त्रं चतुर्थकं लंबोदरं पंचमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं विद्यार्थी लभते विद्यं धनार्थी लभते धनम् पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम् जपेद् गणपते षड्भिर्मार्से फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यः लिखित्वा समर्पयेत् तस्य विद्या भवेत्।